अथ पञ्चमोऽध्यायः। अथ पञ्चमोऽध्यायः। अर्जुन उवाच। अर्जुन उवाच। सन्न्यासं कर्मणां कृष्ण। सन्न्यासं कर्मणां कृष्ण। पुनर्योगं च शंससि। पुनर्योगं च शंससि। यच्छ्रेय एतयोरेकम्। यच्छ्रेय एतयोरेकम्। तन्मे ब्रूहि सुनिश्चितम्। तन्मे ब्रूहि सुनिश्चितम्। श्रीभगवानुवाच। श्रीभगवानुवाच। सन्न्यासः कर्मयोगश्च। सन्न्यासः कर्मयोगश्च। निःश्रेयसकरावुभौ। निःश्रेयसकरावुभौ। तयोस्तु कर्मसन्न्यासात्। तयोस्तु कर्मसन्न्यासात् कर्मयोगो विशिष्यते। कर्मयोगो विशिष्यते। ज्ञेयः स नित्यसन्न्यासी। ज्ञेयः स नित्यसन्न्यासी। यो न द्वेष्टि न काङ्क्षति। यो न द्वेष्टि न काङ्क्षति। निर्द्वन्द्वो हि महाबाहो। निर्द्वन्द्वो हि महाबाहो। सुखं बन्धात् प्रमुच्यते। सुखं बन्धात् प्रमुच्यते। साङ्ख्ययोगौ पृथक् बालाः। साङ्ख्ययोगौ पृथक् बालाः। प्रवदन्ति न पण्डिताः। प्रवदन्ति न पण्डिताः। एकमप्यास्थितः सम्यक्। एकमप्यास्थितः सम्यक्। उभयोर्विन्दते फलम्। उभयोर्विन्दते फलम्। यत्साङ्ख्यैः प्राप्यते स्थानम्। यत्साङ्ख्यैः प्राप्यते स्थानम्। तद्योगैरपि गम्यते। तद्योगैरपि गम्यते। एकं साङ्ख्यं च योगं च। एकं साङ्ख्यं च योगं च। यः पश्यति स पश्यति। यः पश्यति स पश्यति। सन्न्यासस्तु महाबाहो। सन्न्यासस्तु महाबाहो। दुःखमाप्तुमयोगतः। दुःखमाप्तुमयोगतः। योगयुक्तो मुनिर्ब्रह्म। योगयुक्तो मुनिर्ब्रह्म। न चिरेणाधिगच्छति। न चिरेणाधिगच्छति। योगयुक्तो विशुद्धात्मा। योगयुक्तो विशुद्धात्मा। विजितात्मा जितेन्द्रियः। विजितात्मा जितेन्द्रियः। सर्वभूतात्मभूतात्मा। सर्वभूतात्मभूतात्मा। कुर्वन्नपि न लिप्यते। कुर्वन्नपि न लिप्यते। नैव किञ्चित् करोमीति। नैव किञ्चित् करोमीति। युक्तो मन्येत तत्त्ववित्। युक्तो
युक्तो मन्येत तत्त्ववित् पश्यन् शृण्वन् स्पृशन् जिघ्रन् पश्यन् शृण्वन् स्पृशन् जिघ्रन् अश्नन् गच्छन् स्वपन् श्वसन् अश्नन् गच्छन् स्वपन् श्वसन् प्रलपन् विसृजन् गृह्णन् प्रलपन् विसृजन् गृह्णन् उन्मिषन् निमिषन्नपि उन्मिषन् निमिषन्नपि इन्द्रियाणीन्द्रियार्थेषु इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति धारयन् वर्तन्त इति धारयन् ब्रह्मण्याधाय कर्माणि ब्रह्मण्याधाय कर्माणि सङ्गं त्यक्त्वा करोति यः सङ्गं त्यक्त्वा करोति यः लिप्यते न स पापेन लिप्यते न स पापेन पद्मपत्रमिवाम्भसा पद्मपत्रमिवाम्भसा कायेन मनसा बुद्ध्या कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वात्मशुद्धये सङ्गं त्यक्त्वात्मशुद्धये युक्तः कर्मफलं त्यक्त्वा युक्तः कर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम् शान्तिमाप्नोति नैष्ठिकीम् अयुक्तः कामकारेण अयुक्तः कामकारेण फले सक्तो निबध्यते फले सक्तो निबध्यते सर्वकर्माणि मनसा सर्वकर्माणि मनसा सन्न्यस्यास्ते सुखं वशी सन्न्यस्यास्ते सुखं वशी नवद्वारे पुरे देहि नवद्वारे पुरे देहि नैव कुर्वन्न कारयन् नैव कुर्वन्न कारयन् न कर्तृत्वं न कर्माणि न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः लोकस्य सृजति प्रभुः न कर्मफलसंयोगम् न कर्मफलसंयोगम् स्वभावस्तु प्रवर्तते स्वभावस्तु प्रवर्तते नादत्ते कस्यचित् पापम् नादत्ते कस्यचित् पापम् न चैव सुकृतं विभुः न चैव सुकृतं विभुः अज्ञानेनावृतं ज्ञानम् अज्ञानेनावृतं ज्ञानम् तेन मुह्यन्ति जन्तवः तेन मुह्यन्ति जन्तवः ज्ञानेन तु तदज्ञानम् ज्ञानेन तु तदज्ञानम् येषां नाशितमात्मनः येषां नाशितमात्मनः
तेषामादित्यवज्ञानम् तेषामादित्यवज्ञानम् प्रकाशयति तत्परम् प्रकाशयति तत्परम्